इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका सुषमा कुमारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी सोमवासरे फ्रांस देशस्य 3 दिवसीय यात्रायै प्रस्थास्यति। अद्य लोकसभायां प्रवर्तमान आगामि वर्षाय च कृते सामान्य आय व्यय पत्रकस्य विषये चर्चा जाता। दिल्ली निर्वाचन मतगणना श्वः भविष्यति। कृषिमन्त्री शिवराज सिंह चौहानः अद्य EFPO इत्यस्मिन् विषये उक्तवान्। भारतीय रिजर्व बैंकेन अर्थव्यवस्थायां सुदृढीकर्तुं संवर्धयितुं च बलं प्रदत्तम्। अपि च 38तमीय सूरजकुण्ड अन्ताराष्ट्रिय शिल्पमेलकम् अद्य फरीदाबादे उद्घाटितम्। अद्य 42 देशानां 600 प्रतिभागिनः अत्र भागं निर्वहन्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी सोमवासरे फ्रांस देशस्य 3 दिवसीय यात्रायै प्रस्थास्यति। अस्मिन् यात्राकाले मोदी महोदयः पेरिस नगरे फ्रांस देशस्य राष्ट्रपतिना इमैनुअल मैक्रों इत्यनेन सार्धम् आर्टिफिशियल इंटेलिजेंस शिखर सम्मेलनस्य सह अध्यक्षतां विधास्यति। विदेश सचिवः विक्रम मिस्री अद्य नवदिल्ल्याम् एतां सूचनां दत्तवान्। सः अवदत् यत् प्रधानमन्त्री अमेरिकी राष्ट्रपतिना डोनाल्ड ट्रम्पेण सह द्विपक्षीय गोष्ठ्याम् अपि अस्मिन् मासे 12-13 दिनाङ्केषु विधास्यति। अद्य लोकसभायां प्रवर्तमान वर्षस्य सामान्य आयव्यय पत्रकस्य च विषये चर्चा जाता। विमर्शे भागं गृहीत्वा भारतीय जनता पार्टीति दलस्य राव राजेन्द्र सिंहः केन्द्रीय आयव्यय पत्रकस्य प्रशंसाम् अकरोत्। तस्मिन् निर्धनानां कृषकाणां महिलानां च हितस्य पालनं कृतम् इति अवदत्। सः उक्तवान् यत् सर्वकारः कृषकाणां कल्याणं प्रति केन्द्रितः अस्ति तथा च अस्मिन् दिशि अनेकानि उपक्रमाः करोति। देशे वर्धमान पर्यटन विमान उद्योगानां विषये अपि चर्चा कृतवान्। समाजवादी पार्टी इति दलपक्षतः शिवराज सिंहः केन्द्रीय आयव्यय पत्रकस्य विषये आलोचनां कृतवान् यत् राष्ट्रिय कृषकाः स्वस्य उत्पादानाम् उचित मूल्यानि न प्राप्नुवन्ति। तृणमूल दलस्य अभिषेक बनर्जी LPG सिलिण्डर इत्यस्य मूल्यानां वृद्धेः विषयम् उत्थापितवान्। इतः पूर्वं चर्चायाः आरम्भं कुर्वन् कांग्रेस दलस्य धर्मवीर गान्धी आरोपितवान् यत् केन्द्रीय आयव्यय पत्रकस्य राष्ट्रस्य सम्मुखे उपस्थिताः कृषि समस्याः समाधानं कर्तुम् अफला विद्यते। तस्य उपरि चर्चा प्रचलति। दिल्ली निर्वाचन मतगणना श्वः भविष्यति। दिल्ली विधानसभा निर्वाचनस्य मतगणनायाः सर्वाः सज्जाः प्रपूरिताः सन्ति। मतदानस्य गणना प्रातः 8 वादनतः आरभ्यते। मध्याह्न 12 वादनपर्यन्तं परिणामः अपेक्षितः अस्ति। प्रथमं डाक मतपत्राणां गणना भविष्यति। तदनन्तरं EVM यन्त्राणां गणना भविष्यति। दिल्ली प्रदेशस्य मुख्य निर्वाचन अधिकारी R. एलिस वाज इत्यनेन उक्तं यत् दिल्ली प्रदेशे 11 जनपदेषु गणना प्रक्रियायाः कृते 19 गणना केन्द्राणि स्थापितानि सन्ति। अस्य कृते प्रायः 5,000 कर्मचारिणः अन्ये च सहायक कर्मचारिणः नियोजिताः प्रशिक्षिताः च सन्ति। निर्वाचन आयोगेन स्वस्य अन्तर्जालपटले www.eci.gov.in इत्यस्य माध्यमेन प्रवृत्तीनां परिणामानां च प्रसारार्थं सुदृढं पूर्णतया सुरक्षितं च आधारभूत संरचनं निर्मितमस्ति। मतगणना केन्द्रेषु 3-स्तरीय सुरक्षा व्यवस्था कृता अस्ति। आयोगस्य आरक्ष्य अधिकारिणां च नित्य निरीक्षणे सशक्त कक्षेषु EVM मतदानयन्त्राणि अपि स्थापितानि सन्ति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। समामेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एयर चलदूरभाषीय तन्त्रांशेऽपि उपलब्धो भविष्यति।
कृषिमन्त्री शिवराज सिंह चौहानः अद्य उक्तवान् यत् गतवर्षस्य अन्ते यावत् 4,300 कृषि उत्पादक संस्थाः एफपीओ संस्थाः ई अभिधान पोर्टल माध्यमेन पञ्जीकरणम् अस्य पोर्टल इत्यनेन माध्यमेन भवति। राज्यसभायां प्रश्नसमये पूरक प्रश्नानाम् उत्तरं दत्त्वा कृषिमन्त्री उक्तवान् यत् सम्पूर्णे राष्ट्रे अद्यावधि 10,000 एफपीओ संस्थाः निर्मिताः सन्ति। किसान को उच्चतम मूल्य मिले और उच्चतम बोली लगे, वहां वो अपनी फसल बेच पाए। इनाम मोबाइल ऐप के माध्यम से किसान अपनी उपज के ढेर को चारों दिशाओं से फोटो खींच के पोर्टल पर डाल सकता है, जिसे खरीदार बोली लगाने के पहले देख सकते हैं कि कैसा है। इनाम ऐप के माध्यम से किसान अपनी उपज का लाट बना के अपने घर से ही अग्रिम पंजीकरण कर सकता है। भारतीय रिजर्व बैंकेन अर्थव्यवस्थां सुदृढीकर्तुं संवर्धयितुं च पर्श्वन्तरान्तरं नीतिगत रेपोदरं 25 आधार अंकैः सह अपचितं जातम्। अपि च दरमिदं 6.5% न्यूनीभूय सपाद 6% निर्धारितम्। रेपोदरम् एतादृशं कुसीददरं विद्यते ये भारते वाणिज्यिक बैंकं रिजर्व बैंकात् धनं ऋणरूपेण स्वीकुर्वन्ति। केन्द्रीय बैंकस्य गवर्नर संजय मल्होत्रा वर्येण मौद्रिक नीति समित्याः एमपीसी एतस्याः 3 दिवसीय उपवेशनानन्तरम् अद्य मुम्बय्यां घोषणा इयं विहितास्ति। एतस्याः फलस्वरूपेण स्थायी निवेशित सुविधा एसडीएफ इत्यस्य दरं 6% मार्जिनल स्थायी सुविधा एमएसएफ दरं च 6.5% निर्धारितम्। इदं प्रवर्तमान आगामि वर्षाय च कृते विद्यते। प्रशासनेन अद्य प्रतिपादितं यत् जनजातीय क्षेत्रेषु स्वास्थ्य सुविधाः भद्रीकरणाय प्रशासनं विशिष्टं ध्यानं प्रददाति। लोकसभायां पूरक प्रश्नानां समुत्तरन् स्वास्थ्य परिवार कल्याण मन्त्री जगत प्रकाश नड्डा भणितवान् यत् केन्द्र राज्य प्रदेशानां सर्वकारः सक्रिय समर्थनेन विशिष्ट जनजातीय क्षेत्राणां प्रत्येकस्मिन् नागरिकाय श्रेष्ठ भद्रतां चिकित्सा सेवां सुविधां च सुनिश्चेतुं प्रयासरतो विद्यते। इतः प्राक् स्वास्थ्य परिवार कल्याण राज्यमन्त्रिणा अनुप्रिया पटेलेन प्रोक्तं यत् विगत 30 वर्षेषु मातृ मृत्युदरं MMR इति न्यूनीभूय वैश्विक स्तरे 42% संस्थिता जाता। जहां तक एमएमआर का विषय है और आईएमआर का विषय है, भारत ने दुनिया के तुलना में बहुत बेहतरीन प्रगति की है। जहां पिछले 30 वर्षों में ग्लोबल रेट ऑफ डिक्लाइन फॉर एमएमआर 42% रहा है, वहीं भारत के अंदर ये 83% तक पहुंचा है। और इसके साथ ही जो इन्फेंट मोर्टेलिटी रेट है, ग्लोबल रेट ऑफ डिक्लाइन 55% रहा है, लेकिन भारत में इसकी गिरावट की दर 69% रही है। भारतदेशे च इदं 83% विद्यते। जेपी नड्डा वर्येण इदमपि प्रोक्तं यत् मातृ मृत्युदरं 69%तः वैश्विक स्तरे 50% न्यूनीभूता जातास्ति। प्रधानमन्त्रिणा अद्य प्रकाशितं यत् प्रकरणमिदम् आलक्ष्य प्रशासनेन बहवः सार्थक प्रयासाः अपि अस्मिन् दिशि उत्थापिताः। बिहार राज्यस्य एनडीए सांसदैः अद्य संसद् भवने प्रधानमन्त्रिणं नरेन्द्रमोदिनं मिलितवन्तः। सम्भाषणकाले भारतीय जनता पार्टी इति दलस्य सांसदाः केन्द्रीय मन्त्री गिरिराज सिंहः, राजीव रंजन सिंहः, चिराग पासवानः अपि उपस्थिताः आसन्। केन्द्रीय मन्त्रिणा गजेन्द्र सिंह शेखावतेन हरियाणा राज्यस्य मुख्यमन्त्रिणा नयाब सिंह सैनीवर्येण च अद्य फरीदाबाद नगरे 38तमीय सूरजकुण्ड अन्ताराष्ट्रिय शिल्पमेलके उद्घाटन विधा प्रपूरिता। वर्षेऽस्मिन् मेलके मित्र राज्यानि मध्यप्रदेश ओडिशा च वर्तेते। मेलकेऽस्मिन् मिस्र, इथियोपिया, सीरिया, अफगानिस्तान, बेलारूस देशान् समेत्य आहत्य 42 देशानां 600 प्रतिभागिनः भागं निर्वहन्ति। भारतदेशेन प्रबलं प्रतिपादितं यत् बांग्लादेशे गतरात्रौ अनियन्त्रित जनसम्मर्देन किशोरगंज जनपदे बंगबन्धु शेख मुजिबुर रहमानस्य भित्तिचित्राणि प्रतिमाः च ध्वस्तीकृताः। अमेरिकी राष्ट्रपतिना डोनाल्ड ट्रम्पेण इस्राएल अमेरिका देशयोः आधारहीन क्रियाकलापानां विरुध्य अन्ताराष्ट्रिय आपराधिक न्यायालय आईसीसी इत्यस्य प्रकरणस्य सन्दर्भे निर्णयो एकः हस्ताक्षरितः। उत्तराखण्डे हल्द्वानी स्थिते इंदिरा गांधी स्पोर्ट्स कॉम्प्लेक्स खेल प्रांगणे प्रचल्यमाणेषु 38तमीयेषु क्रीडासु अद्य सायंकाले उत्तराखण्डस्य प्रतिस्पर्धा पुरुष होकल निर्णायक द्वन्द्वे अद्य भविष्यति। इति वार्ताः।